ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। पर्व संग्रह पर्व द्वितीयोऽध्यायः। ऋषय ऊचुः समन्तपञ्चकामिति यदुक्तं सूतनन्दन। एतत् सर्वं यथा तत्त्वं श्रोतुमिच्छामहे वयम्। शौतिरुवाच शृणुध्वं भो विप्रा ब्रुवतश्च कथाः शुभाः। समन्तपञ्चकाख्यं च श्रोतुमर्हत सत्तमाः। त्रेता द्वापरयोः सन्धौ रामः शस्त्रभृताम्बरः। असकृत् पार्थिवं क्षत्रं जघानामर्षचोदितः। ससर्वं क्षत्रमुत्साद्य स्ववीर्याणलघुतिः। समन्तपञ्चके पञ्चचकार रौधिरान् हृदान्। शतेषु रुधिराम्भः सुहृदेषु क्रोधमूर्छितः। पितॄन् सन्तर्पयामास रुधिरेणेति नः श्रुतम्। अथर्चिकादयो अभ्येत्य पितरो रामं ब्रुवन्। राम राम महाभाग प्रीताः स्म तव भार्गव। अनया पितृभक्त्या च विक्रमेण तव प्रभो। वरं वृणीष्व भद्रं ते यमिच्छसि महाद्युते। रामोवाच यदि मे पितरः प्रीतो यदनुग्रहता मयि। यच्च रोषाभिभूतेन छत्रमुत्सादितं मया। अतश्च पापान्मुञ्चेऽहमेष मे प्रार्थितो वरः। हृदाश्च तीर्थभूता मे भवेयुर्भुवि विश्रुताः। एवं भविष्यतीत्येवं पितरस्तमथा ब्रुवन्। तं क्षमस्वेति निशिशिधुस्ततः शबीररामः। तेषां समीपे यो देशो हृदानां रुधिराम्भसाम्। समन्तपञ्चकामिति पुण्यं तत्परिकीर्तितम्। येन लिङ्गेन यो देशो युक्तः समुपलक्ष्यते। तेनैव नाम्ना तं देशं वाच्यमाहुर्मनीषिणः। अन्तरे चैव सम्प्राप्ते कलिद्वापरयोरभूत्। समन्तपञ्चके युद्धं कुरु पाण्डवसेनयोः। तस्मिन् परमधर्मिष्ठे देशे भूदोषवर्जिते। अष्टादशसमाजग्मुरक्षौहिण्यो युयुत्सया। समेत्य तं द्विजास्ताश्च तत्रैव निधनं गताः। एतन्नामाभिनिर्वृत्यं तस्य देशस्य वै द्विजाः। पुण्यश्च रमणीयस्य स देशो वः प्रकीर्तितः। तदेतत्कथितं सर्वं मया ब्राह्मणसत्तमाः। यथा देशः स विख्यातस्त्रिषु
प्रख्यातस्त्रिषु लोकेषु सुव्रताः ऋषय ऊचुः अक्षौहिण्य इति प्रोक्तं यत्त्वया सूतनन्दन एतदिच्छामहे श्रोतुं सर्वमेव यथा तथम् अक्षौहिण्या परिमाणं नराश्वरथदन्तिनां यथावच्चैव नो ब्रूहि सर्वं हि विदितं तव। सौतिरुवाच एको रथो गजश्चैको नराः पञ्चपदातयः त्रयश्च तुरगास्तज्ञै पत्तिरित्यभिधीयते पत्तिं तु त्रिगुणामेतामाहुसेनामुखं बुधाः त्रीणि सेनामुखान्येको गुल्म इत्यभिधीयते त्रयो गुल्मा गणो वाहिनी तु गणास्त्रयः स्मृतास्तिस्रस्तु वाहिन्यः प्रतनेति विचक्षणैः चमूस्तु प्रतनास्तिस्नास्तिस्त्रस्तिस्त्रश्च चम्बस्त्वनीकिनी अनीकिनीं दशगुणां प्राहुरक्षौहिणीं बुधाः अक्षौहिण्या प्रसङ्ख्याता रथानां द्विजसत्तमाः संख्यागणिततत्त्वज्ञैः सहस्राण्यैकविंशतिः शतान्युपरि चैवाष्टौ तथा भूयश्च सप्ततिः गजानां च परिमाणमेतदेव विनिर्दिशेत् ज्ञेयं सत्सहस्रं तु सहस्राणि नवैव तु नराणामपि पञ्चाशच्छतानि त्रीणि चानघाः पञ्चषष्टिसहस्राणि तथा श्वानां शतानि च दशोत्तराणि षट्प्राहुर्यथावधिः संख्यया एतामक्षौहिणीं प्राहुः संख्यातत्त्वविदो जनाः यां वः कथितवानस्मि विस्तरेण तपोधनाः एतया संख्यया ह्यासन् कुरु पाण्डवसेनयोः अक्षौहिण्यो द्विजश्रेष्ठाः पिण्डिताष्टादशैव तु समेतास्तत्र वैदेशे तत्रैव निधनं गताः कौरवान् कारणं कृत्वा कालेनाद्भुतकर्मणा आहानि युयुधे भीष्मो दशैव परमास्त्रवित् आहानि पञ्चद्रोणस्तुररक्ष कुरु वाहिनीम् अहनि युयुधे द्वे तु कर्णः परबलार्दनः शल्यो अर्धदिवसं चैव गदायुद्धमतः परम् तस्यैव दिवसस्यान्ते द्रोणिहार्दिक्यगौतमाः प्रसुप्तं निशि विश्वस्तं जघ्नुर्युधिष्ठिरं बलं यत्तु शौनकसत्रे ते भारताख्यानमुत्तमम् जनमेजयस्य तत्सत्रे व्यासशिष्येण धीमता
कथितं विस्तरार्थं च यशो वीर्यं महीक्षिताम् पौष्यं तत्र च पौलोममास्तिकं चादितः स्मृतम् विचित्रार्थपदाख्यानमेकसमयान्वितम् प्रतिपन्नं नरैः प्राज्ञैर्वैराग्यमिव मोक्षिभिः आत्मेव वेदितव्येषु प्रियेष्विव हि जीवितम् इतिहासः प्रधानार्थः श्रेष्ठः सर्वागमेष्वयम् अनाश्रित्येदमाख्यानं कथा भुवि न विद्यते आहारमनपाश्रित्य शरीरस्यैव धारणम् तदेतत् भारतं नाम कविभिस्तुपजीव्यते उदयप्रेप्सुभिर्भृत्यैरभिजात इवेश्वरः इतिहासोत्तमे यस्मिन्नर्पिता बुद्धिरुत्तमा स्वरव्यञ्जनयोः कृतस्नालोकवेदाश्रयेव वाक् तस्य प्रज्ञाविपन्नस्य विचित्रपदपर्वणः सूक्ष्मार्थन्याययुक्तस्य वेदार्थे भूषितस्य च भारतस्येतिहासस्य श्रूयतां पर्वसङ्ग्रहः पर्वानुक्रमणि पूर्वं द्वितीयः पर्वसङ्ग्रहः पौष्यं पौलोममास्तिकमादिरन् अंशावतारणम् ततः सम्भवपर्वोक्तमद्भुतं रोमहर्षणम् दाहोजतुग्रहस्यात्र हैडिम्बं पर्व चोच्यते ततो वक्वधः पर्व चैत्ररथं ततः स्वयंवरो देव्याः पाञ्चाल्याः पर्व चोच्यते क्षात्रधर्मेण निर्जित्य ततो वैवाहिकं स्मृतम् विदुरागमनं पर्व राज्यलम्भस्तथैव च अर्जुनस्य वनेवासः सुभद्राहरणं ततः सुभद्राहरणादूर्ध्वं गेयाहरणहारिका ततः खाण्डवदाहाख्यं तत्रैव मयदर्शनम् सभापर्व ततः प्रोक्तं मन्त्रपर्व ततः परम् जरासन्धवधः पर्व दिग्विजयं तथा पर्व दिग्विजयादूर्ध्वं राजसूयिकमुच्यते ततश्चार्घाभिहरणं शिशुपालवधस्ततः द्यूतपर्व ततः प्रोक्तमनुद्यूतमतः परम् तत आरण्यकं पर्व किर्मीरवध एव च अर्जुनस्याभिगमनं पर्व गेयमतः परम् ईश्वरार्जुनयोर्युद्धं पर्व कैरातसंगीतम् इन्द्रलोकाभिगमनं पर्व गेयमतः परम् नलोपाख्यानमपि च धार्मिकं करुणोदयम् तीर्थयात्रा ततः पर्व कुरुराजस्य धीमतः
जटासुरवधः पर्व यक्षयुद्धमतः परम् निवातकवचैर्युद्धं पर्व चाजगरं ततः मार्कण्डेयसमस्या च पर्वानन्तरमुच्यते संवादस्य ततः पर्व द्रौपदी सत्यभामयोः घोषयात्रा ततः पर्व सपनोद्भवं ततः व्रीहिद्रौणिकमाख्यानमैन्द्रदुम्नं तथैव च द्रौपदीहरणं पर्व जयद्रथविमोक्षणं पतिव्रताया माहात्म्यं सावित्र्याश्चैवमद्भुतं रामोपाख्यानमत्रैव पर्व गेयमतः परम् कुण्डलाहरणं पर्व ततः परमिहोच्यते आरणेयं ततः पर्व वैराटं तदनन्तरं पाण्डवानां प्रवेशस्य समयस्य च पालनम् कीचकानां वधः पर्व गोग्रहणं ततः अभिमन्युश्च वैराट्या पर्व वैवाहिकं स्मृतम् उद्योगपर्व विकेयमतूर्ध्वं महाद्भुतं ततः सञ्जययानाख्यं पर्वं गेयमतः परम् प्रजागरं तथा पर्व धृतराष्ट्रस्य चिन्तया पर्व सनत्सुजातं वै गुह्यमाध्यात्मदर्शनम् यानसन्धिस्ततः पर्व भगवद्ध्यानमेव च मातलीयमुपाख्यानं चरितं गालवस्य च सावित्रं वामदेव्यं च वैन्योपाख्यानमेव च जामदग्न्यमुपाख्यानं पर्वं षोडशराजिकम् सभाप्रवेशः कृष्णस्य विदुलापुत्रशासनम् उद्योगः सैन्यनिर्याणं विश्वोपाख्यानमेव च गेयं विवादपर्वात्र कर्णस्यापि महात्मनः निर्याणं च ततः पर्व कुरुपाण्डवसेनयोः रथातिरथसंख्या च पर्वोक्तं तदनन्तरम् उलूकदूतागमनं पर्वामर्षविवर्धनम् अम्बोपाख्यानमत्रैव पर्व गेयमतः परम् भीष्माभिषेचनं पर्व ततश्चाद्भुतमुच्यते जम्बूखण्डविनिर्माणं पर्वोक्तं तदनन्तरम् भूमिपर्व ततः प्रोक्तं द्वीपविस्तारकीर्तनं पर्वोक्तं भगवद्गीता पर्व भीष्मवधस्ततः द्रोणाभिषेचनं पर्व संसप्तकवधस्ततः अभिमन्युवधः पर्व प्रतिज्ञा पर्व चोच्यते जयद्रथवधः पर्व घटोत्कचवधस्ततः ततो द्रोणवधः पर्व विज्ञेयं लोमहर्षणम् मोक्षो नारायणास्त्रस्य पर्वानन्तरमुच्यते
कर्णपर्व ततो गेयं शल्यपर्व ततः परम् ह्रदप्रवेशनं पर्व गदायुद्धमतः परम् सारस्वतं ततः पर्व तीर्थवंशानुकीर्तनम् अत ऊर्ध्वं सुबीभत्सं पर्व सौप्तिकमुच्यते ऐशिकं पर्व चोत्तिष्ठ मत ऊर्ध्वं सुदारुणं जलप्रदानिकं पर्व स्त्रीविलापस्ततः परम् श्राद्धपर्व ततो गेयं कुरूणामौर्ध्वदेहिकं चार्वाकनिग्रह पर्व रक्षसो ब्रह्मरूपिणः आभिषेचनिकं पर्व धर्मराजस्य धीमतः प्रविभागो ग्रहाणां च पर्वोक्तं तदनन्तरम् शान्तिपर्व ततो यत्र धर्मराजधर्मानुशासनम् आपद्धर्मस्य पर्वोक्तं मोक्षधर्मस्ततः परम् सुखप्रश्नाभिगमनं ब्रह्मप्रश्नानुशासनम् प्रादुर्भावस्य दुर्वासः संवादश्चैव मायया ततः पर्व परिज्ञेयमानुशासनिकं परम् स्वर्गारोहणिकं चैव ततो भीष्मस्य धीमतः ततो अश्वमेधिकं पर्व सर्वपापप्रणाशनम् अनुगीता ततः पर्व गेयमध्यात्मवाचकम् पर्व चाश्रमवासाख्यं पुत्रदर्शनमेव च नारदागमनं पर्व ततः परमिहोच्यते मौसलं पर्व चोत्तिष्ठं ततो घोरं सुदारुणम् महाप्रस्थानिकं पर्व स्वर्गारोहणिकं ततः हरिवंशस्ततः पर्व पुराणं किल संगीतम् विष्णुपर्व शिशुश्चर्या विष्णोः कंसवधस्तथा भविष्यपर्व चाप्युक्तं खिलेष्वेवाद्भुतं महत् एतत् पर्व शतं पूर्णं व्यासेनोक्तं महात्मना यथावत्सूतपुत्रेण लोमहर्षणिना ततः उक्तानि नैमिषारण्ये पर्वाण्यष्टादशैव तु समासो भारतस्यायमन्त्रोक्तः पर्वसङ्ग्रहः पौष्यं पौलोममास्तिकमदिरं सावतारणम् सम्भवो जतुवेस्माख्यं हिडिम्बकयोर्वधः तथा चैत्ररथं देव्याः पाञ्चाल्याश्च स्वयंवरः क्षात्रधर्मेण निर्जित्य ततो वैवाहिकं स्मृतम् विदुरागमनं चैव राज्यलम्भस्तथैव च वनवासो अर्जुनस्यापि सुभद्राहरणं ततः
हरणाहरणं चैव दहनं खाण्डवस्य च मयस्य दर्शनं चैव आदिपर्वणि कथ्यते। पौषे पर्वणि माहात्म्यमुत्तङ्कस्योपवर्णितं पौलोमे भृगुवंशस्य विस्तारः परिकीर्तितः आस्तिके सर्वनागानां गरुडस्य च सम्भवः क्षीरोदमथनं चैव जन्मोच्चैस्रवसस्तथा यजतः सर्पसत्रेण राज्ञः परीक्षितस्य च कथेयमभिनिवृत्तः प्रवृत्तानां महात्मनां विविधाः सम्भवा राज्ञा मुक्ताः सम्भवपर्वणि अन्येषां चैव शूराणां वृषिर्द्वैपायनस्य च अंशावतरणं चात्र देवानां परिकीर्तितं दैत्यानां दानवानां च यक्षाणां च महोजसां नागानामथ सर्पाणां गन्धर्वाणां पतत्रिणाम् अन्येषां चैव भूतानां विविधानां समुद्भवः महर्षेराश्रमपदे कर्णवस्य च तपस्विनः शकुन्तलायां दुष्यन्तात् भरतश्चापि जग्गीवान् यस्य लोकेषु नाम्नेदं प्रथितं भारतं कुलम् वसूनां पुनरुत्पत्तिर्भागीरथ्यां महात्मनां शान्तनुर्वेश्य मणिगुणस्तेषां चारोहणं दिवि तेजोंशानां च सम्पातो भीष्मस्याप्यत्र सम्भवः राज्यान्निवर्तनं तस्य ब्रह्मचर्यव्रते स्थितिः प्रतिज्ञापालनं चैव रक्षा चित्राङ्गदस्य च हते चित्राङ्गदे चैव रक्षा भ्रातुर्वीयसः विचित्रवीर्यस्य तथा राज्ये सम्प्रतिपादनम् धर्मस्य नृषुः सम्भूतिरणि माण्डव्यशापजा कृष्णद्वैपायनश्चैव प्रसूतिर्वरदानजा धृतराष्ट्रस्य पाण्डोश्च पाण्डवानां च सम्भवः वारणावतयात्रायां मन्त्रो दुर्योधनस्य च कूटस्य धार्तराष्ट्रेण प्रेषणं पाण्डवान् प्रति हितोपदेशश्च पथि धर्मराजस्य धीमतः विदुरेण कृतो यत्र हितार्थं लेक्षभाषया विदुरस्य च वाक्येन सुरङ्गोपक्रमक्रिया निषाद्याः पञ्चपुत्रायाः सुप्ताया जतुविष्मणि पुरोचनस्य चात्रैव दहनं सम्प्रकीर्तितम् पाण्डवानां वने घोरे हिडिम्बायाश्च दर्शनम् तत्रैव च हिडिम्बस्य वधो भीमान्महाबलात् घटोत्कचस्य चोत्पत्तिरत्रैव परिकीर्तिता
महर्षिदर्शनं चैव व्यासस्यामिततेजसः तदाज्ञयैकचक्रायां ब्राह्मणस्य निवेशने अज्ञानचर्यया वासो यत्र तेषां प्रकीर्तितः वकस्य निधनं चैव नागराणां च विस्मयः सम्भवश्चैव कृष्णायां द्रष्टुम्नश्च तस्य चैव ब्रह्मणात् समुपसृत्य व्यासवाक्यप्रचोदिताः द्रौपदीं प्रार्थयन्तस्ते स्वयंवरतिद्रक्षया पाञ्चालानभितो जग्मुर्यत्र कौतूहलान्विता अङ्गारपर्णं निर्जित्य गङ्गाकूले अर्जुनस्तदा सख्यं कृत्वा ततस्तेन तस्मादेव च शुश्रुवे तापत्यमथ वासिष्ठमौर्वं चाख्यानमुत्तमम् भ्रातृभिः सहितः सर्वैः पञ्चालानभितो ययो पञ्चालनगरे चापि लक्ष्यं भित्त्वा धनञ्जयः द्रौपदीं लब्धवानत्र मध्ये सर्वमहीक्षितां भीमसेनार्जुनौ यत्र संरप्तान् पृथिवीपतीन् शल्यकर्णौ च तरसा जितवन्तो महाम्रधे दृष्ट्वा तयोच्च तद्वीर्यं प्रमेयममानुषम् शङ्कमानो पाण्डवास्तान् रामकृष्णो महामती जग्मतुस्तैः समागन्तुं शालां भार्गववेश्मनि पञ्चानामेकपत्नीत्वे विमर्शो द्रुपदस्य च धन्यवाद। पार्ट 1। भगवते वासुदेवाय। ओम नमो भगवते। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। पंचेन्द्रियाणामुपाख्यानमत्रैवाद्भुतमुच्यते। पंचेन्द्रियाणामुपाख्यानमत्रैवाद्भुतमुच्यते। द्रौपद्यादेव विहितो विवाहश्चाप्यमानुषः क्षत्तुश्च धृतराष्ट्रेण प्रेषणं पाण्डवान् प्रति विदुरस्य च सम्प्राप्तिर्दर्शनं केशवस्य च खाण्डवप्रस्थवासश्च तथा राज्यार्धसर्जनं नारदस्याज्ञया चैव द्रौपद्याः समैक्रिया सुन्दोपसुन्दयोस्तद्वदाख्यानं परिकीर्तितम् अनन्तरं च द्रौपद्याः साहसीनं युधिष्ठिरम् अनुप्रविश्य
प्रार्थे फाल्गुनो ग्रहचायुधं मोक्षयित्वा गृहं गत्वा विप्रार्थं कृतनिश्चयः समयं पालयन् वीरो वनं यत्र जगामः पार्थस्य वनवासे च उलूप्यापतिसङ्गमः पुण्यतीर्थानुसंज्ञानं बभ्रुवाहनजन्म च तत्रैव मोक्ष्यामास पञ्चसु अप्सरसः शुभाः शापात् ग्राहत्वमापन्ना ब्राह्मणस्य तपस्विना प्रभासतीर्थे पार्थेन कृष्णस्य च समागमः द्वारकायां सुभद्रा च कामयानेन कामिनी वासुदेवस्यानुमते प्राप्ता चैव किरीटिना गृहीत्वा हरणं प्राप्ते कृष्णे देवकीनन्दने अभिमन्योः सुभद्रायां जन्म चोत्तमतेजसः द्रौपद्यास्तनयानां च सम्भवो अनुप्रकीर्तितः विहारार्थं च गतयोः कृष्णयोर्यमुनामनु सम्प्राप्तिश्चक्रधरधनुषोः खाण्डवस्य च दाहनं मयस्य मोक्षोज्ज्वलनात् भुजङ्गस्य च मोक्षणं महर्षिर्मन्दपालस्य शार्ङ्गर्याः तनयसम्भवः इत्येतदादिपर्वोक्तं प्रथमं बहुविस्तरम् अध्यायानां शते द्वे तु संख्याते परमर्षिणा सप्तविंशतिरध्याया व्यासेनोत्तमतेजसा अष्टौ श्लोकसहस्राणि अष्टौ श्लोकशतानि च श्लोकाश्च चतुराशीतिर्मुनिनोक्ता महात्मना द्वितीयं तु सभापर्व बहुवृत्तान्तमुच्यते सभाक्रिया पाण्डवानां किङ्कराणां च दर्शनं लोकपालसभाख्यानं नारदाद्देवदर्शिनः राजसूयस्य चारम्भो जरासन्धवधस्तथा गिरिवज्रेऽनिरुद्धानां नारदाद् गिरिवज्रेऽनिरुद्धानां राज्ञां कृष्णेन मोक्षणं तथा दिग्विजयोऽत्रैव पाण्डवानां प्रकीर्तितः राज्ञामागमनं चैव सार्हणानां महाक्रतौ राजसूये अर्घसंवादे शिशुपालवधस्तथा यज्ञे विभूतिं तां दृष्ट्वा दुःखमर्षान्वितस्य च दुर्योधनस्यावहासो भीमेन च सभातले यत्रास्य मन्युरुद्भूतो येन द्यूतमकारयत् यत्र धर्मसुतं द्यूते शकुनिः कितवो अजयत् यत्र द्यूतार्णवेमग्नं द्रौपदीं नौरिवार्णवात् धृतराष्ट्रो महाप्राज्ञः स्नुषां परमदुःखिताम्
तारयामास तांस्तीरान् ज्ञात्वा दुर्योधनो नृपः पुनरेव ततो द्विते समाह्य वयत्पाण्डवान् जित्वा स वनवासाय प्रेषयामास तांस्ततः एतत् सर्वं सभापर्वसमाख्यातं महात्मना अध्यायाः सप्ततिर्गेयास्तथा चाष्टौ प्रसङ्ख्यया श्लोकानां 200 तु पञ्चश्लोकशतानि च श्लोकाश्चैकादश गेया पर्वण्यस्मिन् द्विजोत्तमा अतः परं तृतीयं तु गेयमारण्यकं महत् वनवासं प्रयातेषु पाण्डवेषु महात्मसु पौरानुगमनं चैव धर्मपुत्रस्य धीमतः अन्नौषधीनां च कृते पाण्डवेन् महात्मना द्विजानां भरणार्थं च कृतमाराधनं रवे धौम्योपदेशात्तिग्मांशु प्रसादन्नसम्भवः इत च ब्रुवतः छत्तुः परित्यागो अम्बिकासुतात् त्यक्तस्य पाण्डुपुत्राणां समीपगमनं तथा पुनरागमनं चैव धृतराष्ट्रस्य शासनात् कर्णप्रोत्साहनाच्चैव धार्तराष्ट्रस्य दुर्मतेः वनस्थान् पाण्डवान् हन्तुं मन्त्रो दुर्योधनस्य च तं दुष्टभावं विज्ञाय व्यासस्यागमनं द्रुतं निर्याणप्रतिषेधस्य सुरभ्याख्यानमेव च मैत्रेयागमनं चात्र राज्ञश्चैवानुशासनं शापोत्सर्गस्य तेनैव राज्ञो दुर्योधनस्य च किर्मीरस्य वधश्चात्र भीमसेनेन संयुगे वृष्णीनामागमश्चात्र पञ्चालानां च सर्वशः श्रुत्वा शकुनिना द्यूते निकृत्या निर्जितांश्च तान् क्रुद्धस्यानुप्रशमनं हरेश्चैव किरीटिनं परिदेवनं च पञ्चाल्या वसुदेवस्य सन्निधौ आश्वासनं च कृष्णेन दुःखार्तायाः प्रकीर्तितम् तथा सौभवदाख्यानमत्रैवोक्तं महर्षिणा सुभद्रायाः सुपुत्रायाः कृष्णेन द्वारिकां पुरीं नयनं द्रौपदेयानां दृष्टद्युम्नेन चैव प्रवेशः पाण्डवेयानां ब्रह्मे द्वैतवने ततः धर्मराजस्य चात्रैव संवादः कृष्णया सह संवादस्य तथा राज्ञा भीमस्यापि प्रकीर्तितः समीपं पाण्डुपुत्राणां व्यासस्यागमनं तथा प्रतिस्मृत्याथ विद्याया दानं राज्ञो महर्षिणा गमनं काम्यके चापि व्यासे प्रतिगते ततः अस्त्रहेतुर्विवासस्य पार्थस्यामिततेजसः महादेवेन युद्धं च किरातवपुषा सह दर्शनं लोकपालानामस्त्रप्राप्तिस्तथैव च
गमनमस्त्रार्थे च किरीटिनः यत्र चिन्ता समुत्पन्ना धृतराष्ट्रस्य भूयसी दर्शनं बृहदस्वस्य महर्षिर्भावितात्मनः युधिष्ठिरस्य चार्तस्य व्यसनं परिदेवनं नलोपाख्यानमत्रैव धर्मिष्ठं करुणोदयं दमयन्त्या स्थिर्यत्र नलस्य चरितं तथाक्षहृदयप्राप्तिस्तस्मादेव महर्षितः लोमशस्यागमस्तत्र स्वर्गात् पाण्डुसुतान् प्रति वनवासगतानां च पाण्डवानां महात्मनां स्वर्गे प्रवृत्तिराख्याता लोमशेनार्जुनस्य वै सन्देशादर्जुनस्यात्र तीर्थाभिगमनक्रिया तीर्थानां च फलप्राप्तिः पुण्यत्वं चापि कीर्तितम् पुलस्त्यतीर्थयात्रा च नारदेन महर्षिणा तीर्थयात्रा च तत्रैव पाण्डवानां महात्मनां कर्णस्य परिमोक्षो अत्र कुण्डलाभ्यां पुरन्दरात् तथा यज्ञविभूतिश्च गयस्यात्र प्रकीर्तिता अगस्त्यतमपि चाख्यानं यत्र वातापि भक्षणं लोपामुद्राभिगमनं पत्यार्थमृषेस्तथा ऋष्यशृङ्गस्य चरितं कौमारब्रह्मचारिणः जाम्दग्न्यस्य रामस्य चरितं भूरितेजसः कार्तवीर्यवधो यत्र हैहयानां च वर्ण्यते प्रभासतीर्थे पाण्डूनां वृष्णिभिश्च समागमः सौकन्यमपि चाख्यानं च्यवनो यत्र भार्गवः शर्यातियज्ञेन सत्यो कृतवान् सोमपीतिनो ताभ्यां च यत्र समुनिर्यौवनं प्रतिपादितः मान्धातुश्चाप्युपाख्यानं राज्ञो अत्रैव प्रकीर्तितं जन्तूपाख्यानमत्रैव यत्र पुत्रेण सोमकः पुत्रार्थमयजत् राजा लेभे पुत्रशतं च सः ततः शेनकपौतीयमुपाख्यानमुत्तमम् इन्द्राग्नी यत्र धर्मस्य जिज्ञासार्थं शिविं नृपम् अष्टावक्रीयमत्रैव विवादो यत्र वन्दिना अष्टावक्रस्य विप्रशर्षेर्जनकस्याध्वरे अभवत् नैयायिकानां मुख्येन वरुणस्यात्मजेन च पराजितो यत्र बन्दी विवादेन महात्मना विजित्य सगरं प्राप्तं पितरं लब्धवान् ऋषिः यवकृतस्य चाख्यानं रैभ्यस्य च महात्मनः गन्धमादनयात्रा च वासो नारायणाश्रमे नियुक्तो भीमसेनस्य द्रौपद्या गन्धमादने व्रजन्पथि महाबाहुर्दृष्टवान् पवनात्मजं कदलीखण्डमध्ये
मध्यस्थं हनुमन्तं महाबलं यत्र सौगन्धिकार्ये असौ नलिनीं तामदर्शयत् यत्रास्य युद्धमभवत् सुमहद्राक्षसैः सह यक्षैश्चैव महावीर्यैर्मणिमत्प्रमुखैस्तथा जटासुरस्य च वधो राक्षसस्य वृकोदरात् वृषपर्वणश्च राजर्षेस्ततोऽभिगमनं स्मृतम् आष्टिसेनाश्रमे चैषां गमनं वास एव च प्रोत्साहनं च पाञ्चाल्या भीमस्यात्र महात्मनः कैलासारोहणं प्रोक्तं यत्र यक्षैर्बलोत्कटैः युद्धमासीन्महाघोरं मणिमत्प्रमुखैः सह समागमश्च पाण्डूनां यत्र वै श्रवणेन च समागमश्चार्जुनस्य तत्रैव भ्रातृभिः सह अवाप्य दिव्यान्यस्त्राणि गुर्वर्थं सव्यसाचिना निवातकवचैर्युद्धं हिरण्यपुरवासिभिः निवातकवचैर्घोरैर्दानवैः पौलोमैः कालकेयैश्च यत्र युद्धं किरीटिनः वधश्चैषां समाख्यातो राज्ञस्तेनैव धीमता अस्त्रसन्दर्शनारम्भो धर्मराजस्य सन्निधौ पार्थस्य प्रतिषेधश्च नारदेन सुरर्षिणा अवरोहणं पुनश्चैव पाण्डूनां गन्धमादनात् भीमस्य ग्रहणं चात्र पर्वताभोगवर्ष्मणा भुजगेन्द्रेण बलिना तस्मिन् सुगहने वने अमोक्षयद् यत्र चैनं प्रश्नानुक्त्वा युधिष्ठिरः काम्यकाकमनं चैव पुनस्तेषां महात्मनां तत्रस्तांश्च पुनर्द्रष्टुं पाण्डवान् पुरुषर्षभान् वासुदेवस्यागमनमत्रैव परिकीर्तितम् मार्कण्डेयसमस्यायामुपाख्यानानि सर्वशः पृथुर्वैन्यस्य यत्रोक्तमाख्यानं परमर्षिणा संवादस्य सरस्वत्यास्तार्क्ष्यर्षिषु महात्मनः मत्स्योपाख्यानमत्रैव प्रोच्यते तदनन्तरम् मार्कण्डेयसमस्या च पुराणं परिकीर्त्यते ऐन्द्रद्युम्नमुपाख्यानं धौन्धुमारं तथैव च पतिव्रतायाश्चाख्यानं तथैवाङ्गिरसं स्मृतम् द्रौपद्याः कीर्तितश्चात्र संवादः सत्यभामया पुनर्द्वैतवनं चैव पाण्डवाः समुपागताः घोषयात्रा च गन्धर्वैर्यत्र बद्धः सुयोधनः ह्रियमाणस्तु मन्दात्मा मोक्षितोऽसौ किरीटिना धर्मराजस्य चात्रैव मृगस्वप्ननिदर्शनम्
काम्यके काननश्रेष्ठे पुनर्गमनमुच्यते बृहद्रौणिकमाख्यानमत्रैव बहुविस्तरम् दुर्वाससोऽप्युपाख्यानमत्रैव परिकीर्तितम् जयद्रथेनापहारो द्रौपद्याश्च श्रमान्तरात् यत्रैनमन्वयाद् भीमो वायुवेगसमो जवे चक्रे चैनं पञ्चशिखं यत्र भीमो महाबलः रामायणमुपाख्यानमत्रैव बहुविस्तरम् यत्र रामेण विक्रम्य निहतो रावणो युधि सावित्र्याश्चाप्युपाख्यानमत्रैव परिकीर्तितम् कर्णस्य परिमोक्षो अत्र कुण्डलाभ्यां पुरन्दरात् यत्रास्य शक्तिं तुष्टो अवसादादेकवधाय च आरणेयमुपाख्यानं यत्र धर्मो अन्वशात् सुतं जग्मुर्लब्ध्वा यत्र पाण्डवाः पश्चिमां दिशम् एतदारण्यकं पर्व तृतीयं परिकीर्तितम् अत्राध्यायशते द्वे तु संख्यया परिकीर्त्यते एकोनसप्ततिश्चैव तथाध्यायाः प्रकीर्तिताः एकादशसहस्राणि श्लोकानां षट्शतानि च चतुष्षष्टिस्तथा श्लोका पर्वण्यस्मिन् प्रकीर्तिता अतः परं निबोधेदं वैराटं पर्वविस्तरम् विराटनगरे गत्वा शमशाने विपुलां शमीं दृष्ट्वा सन्निदधुस्तत्र पाण्डवाः युधान्युत यत्र प्रविश्य नगरं छद्मना न्यवसंस्तु ते पाञ्चालीं प्रार्थयानस्य कामोपहतचेतसः दुष्टात्मनो वधो यत्र कीचकस्य ब्रकोदरात् पाण्डवान्वेषणार्थं च राज्ञो दुर्योधनस्य च चाराः प्रस्थापिताश्चात्र निपुणाः सर्वतो दिशं न च प्रवृत्तिस्तैर्लब्धा पाण्डवानां महात्मनां गोग्रहस्य विराटस्य त्रिगतैः प्रथमं कृतः यत्रास्य युद्धं सुमहत् तैराशील्लोमहर्षणं ह्रियमाणस्य यत्रासौ भीमसेनेन मोक्षितः गोधनं च विराटस्य मोक्षितं यत्र पाण्डवैः अनन्तरं च कुरुभिस्तस्य गोग्रहणं कृतं समस्ता यत्र पार्थेन निर्जिताः कुरवो युधि प्रत्याहृतं गोधनं च विक्रमेण किरीटेन विराटेनोत्तरा दत्ताश्नुषा यत्र किरीटेन अभिमन्युं समुद्दिश्य सौभद्रमरिघातिनं चतुर्थमेतद्विपुलं वैराटं पर्ववर्णितम् अत्रापि परिसङ्ख्याता
सप्तषष्ट्यायाः परमर्षिणा सप्तषष्टिरथो पूर्णा श्लोकानामपि मे शृणु श्लोकानां द्विसहस्रे तु श्लोकाः पञ्चाशदेव तु उक्तानि वेदविदुषा पर्वण्यस्मिन् महर्षिणा उद्योगपर्वविज्ञेयं पञ्चमं शृण्वन्तः परम् उपप्लव्ये निविष्टेषु पाण्डवेषु जिगीषया दुर्योधनो अर्जुनश्चैव वासुदेवमुपस्थितौ साहाय्यमस्मिन् समरे भवान्नो कर्तुमर्हति इत्युक्ते वचने कृष्णो यत्रोवाच महामतिः अयुध्यमानमात्मानं मन्त्रिणं पुरुषर्षभो अक्षौहिणीं वा सैन्यस्य कस्य किं वा ददाम्यहं ब्रवीदुर्योधनः सैन्यं मन्दात्मा यत्र दुर्मतिः अयुध्यमानं सचिवं वव्रे कृष्णं धनञ्जयः मद्रराजं च राजानमायान्तं पाण्डवान् प्रति उपहारैर्वञ्चयित्वा वर्तमन्येव सुयोधनः वरदं तं वरं वव्रे साहाय्यं क्रियतां मम शल्यस्तस्मै प्रतिश्रुत्य जगामोद्दिश्य पाण्डवान् शान्तिपूर्वं चाकथयत् यत्रेन्द्रविजयं नृपः पुरोहितप्रेषणं च पाण्डवैः कौरवान् प्रति वैचित्र्यवीर्यस्य वचः समादाय पुरोधशः तथेन्द्रविजयं चापि यानं चैव पुरोधशः सञ्जयं प्रेषयामास समार्थी पाण्डवान् प्रति यत्र दूतं महाराजो धृतराष्ट्रः प्रतापवान् श्रुत्वा च पाण्डवान् यत्र पुरोगमान् प्रजागरः प्रजज्ञे धृतराष्ट्रस्य चिन्तया विदुरो यत्र वाक्यानि विचित्राणि हतानि च श्रावयामास राजानं धृतराष्ट्रं मनीषिणं तथा सनत्सुजातेन यत्राध्यात्ममनुमत्तमं मनस्तापान्वितो राजा श्रावितः श्लोकलालसः प्रभाते राजसमितौ सञ्जयो यत्र वा विभो एकात्म्यं वासुदेवस्य प्रोक्तवान् अर्जुनस्य च यत्र कृष्णोदयापन्नः सन्धिमिच्छन् महामतिः स्वयमागच्छमं कर्तुं नगरं नागसाह्वयं प्रत्याख्यानं च कृष्णस्य राज्ञा दुर्योधनेन वै समार्थे याचमानस्य पक्षयोरुभयोर्हितं दम्भोद्भवस्य चाख्यानमत्रैव परिकीर्तितं वरान्वेषणमत्रैव मातलेश्च महात्मनः महर्षेश्चापि चरितं कथितं गालवस्य वै विदुलायाश्च पुत्रस्य प्रोक्तं चाप्यनुशासनं कर्णदुर्योधनादीनां दुष्टं विज्ञाय मन्त्रितं योगेश्वरत्वं कृष्णेन यत्र राजा प्रदर्शितं रथमारोप्य कृष्णेन यत्र कर्णोऽनुमन्त्रितः उपायपूर्वं शौटिर्यात् प्रत्याख्यातश्च तेन सह आगम्य ह्यस्तिन
पुरादुपलभ्य मरिन्दमः पाण्डवानां यथा वृत्तं सर्वमाख्यातवान् हरिः। ते तस्य वचनं श्रुत्वा मन्त्रयित्वा च यद्धितं साङ्ग्रामिकं ततः सर्वं चक्रुः परन्तपाः। ततो युद्धाय निर्यात्रा नरास्वरथ दन्तिनः नगराद्धास्तिनपुरात्पलसंख्यानमेव च यत्र राज्ञा ह्युलूकस्य प्रेषणं पाण्डवान् प्रति स्वभाविनि महायुद्धे दौत्येन कृतवान् प्रभु रथातिरथसंख्यानम्बोपाख्यानमेव च। एतत्सु बहुवृत्तान्तं पञ्चमं पर्व भारते उद्योगपर्व निर्दिष्टं सन्धिविग्रहमिश्रितम् अध्यायानां शतं प्रोक्तं षडशीतिर्महर्षिणा श्लोकानां षट्सहस्राणि तावन्तेव शतानि च। श्लोकाश्च 90 प्रोक्तास्तथैवाष्टौ महात्मना व्यासेनोदारमतिना पर्वण्यस्मिंस्तपोधनः। अतः परं विचित्रार्थं भीष्मपर्व प्रचक्षते जम्बूखण्डविनिर्माणं यत्रोक्तं सञ्जयेनः यत्र युधिष्ठिरं सैन्यं विषादमगमत्परं यत्र युद्धं भूद्घोरं दशाहानिषु दारुणं कश्मलं यत्र पार्थस्य वासुदेवो महामतिः मोहजं नाशयामास हेतुभिर्मोक्षदर्शिभिः समीक्ष्याधोक्षजः विक्षिप्रं युधिष्ठिरहिते रथादाप्लुप्य वेगेन स्वयं कृष्ण उदारधि प्रतोदपाणिराधावद्भीष्मं हन्तु व्यपेतभिः। वाक्यप्रतोदाभिहितो यत्र कृष्णेन पाण्डवः गाण्डीववधन्वा समरे सर्वशस्त्रभृतां शिखण्डिनं पुरस्कृत्य यत्र पार्थो महाधनुः विनिघ्नन्निशितैर्बाणैः रथात् भीष्ममपातयत् शरतल्पगतश्चैव भीष्मो यत्र बभूवः। षष्ठमेतत्समाख्यातं भारते पर्व विस्तृतम् अध्यायानां शतं प्रोक्तं तथा सप्तदशापरे पञ्चश्लोकसहस्राणि संख्ययाष्टौशतानि च श्लोकाश्च चतुरशीतिरस्मिन् पर्वणि कीर्तिताः व्यासेन वेदविदुषा संख्याता भीष्मपर्वणि द्रोणपर्व ततश्चित्रं बहुवृत्तान्तमुच्यते सेनापत्ये अभिषिक्तोऽथ यत्राचार्यः प्रतापवान् दुर्योधनस्य प्रीत्यर्थं प्रतिजज्ञे महस्रवित् ग्रहणं धर्मराजस्य पाण्डुपुत्रस्य धीमतः यत्र संसप्तकाः पार्थे मपनिन्युरणाजिरात् भगदत्तो महाराजो यत्र शक्रशमो युधि सुप्रतीकेन नागेन सहि शान्तः किरीटिना
यत्राभिमन्युं बहवो जघ्नुरेकं महारथा जयद्रथमुखा बालं शूरमप्राप्तयौवनम् हते अभिमन्यौ क्रुद्धेन यत्र पार्थेन संयुगे अक्षौहिणीः सप्त हत्वा हतो राजा जयद्रथः यत्र भीमो महाबाहुः सत्यकिश्च महारथः अन्वेषणार्थं पार्थस्य युधिष्ठिरनृपाज्ञया प्रविष्टो भारतीं सेनां प्रदर्श्यां शूरैरपि संसप्तकावशेषं च कृतं निःशेषमाहवे संसप्तकानां वीराणां कोटयो नवमहात्मनां किरीटिनाभिनिष्क्रम्य प्रापिता यमसादनं धृतराष्ट्रस्य पुत्राश्च तथा पाषाणयोधेन नारायणाश्च गोपालाः समरे चित्रयोधिनः अलम्बुषः श्रुतायुश्च जलसन्धश्च वीर्यवान् सौमदत्तिर्विराटश्च द्रुपदश्च महारथः घटोत्कचादयश्चान्ये निहता द्रोणपर्वणि अश्वत्थामपि चात्रैव द्रोणे युधि निपातिते अस्त्रं प्रादुश्चकारोग्रं नारायणमर्षितः आग्नेयं कीर्त्यते यत्र रुद्रमाहात्म्यनुत्तमं व्यासस्य चाप्यागमनं माहात्म्यं कृष्णपार्थयोः सप्तमं भारते पर्व महदेतदुदाहृतं यत्र ते पृथ्वीपालाः प्रायशो निधनं गता द्रोणपर्वणि ये शूरा निर्दिष्टाः पुरुषर्षभा अत्राध्यायशतं प्रोक्तं तथाध्यायास्तसप्ततिः अष्टौ श्लोकसहस्राणि तथा नवशतानि च श्लोका नव तथैवात्र संख्यातास्तत्त्वदर्शिना पाराशर्येण मुनिना संचिन्त्य द्रोणपर्वणि अतः परं कर्णपर्व प्रोच्यते परमाद्भुतं सारथे विनियोगश्च मत्र राजस्य धीमता आख्यातं यत्र पौराणं त्रिपुरस्य निपातनं प्रयाणे परुषश्चात्र संवादः कर्णशल्ययो हंसकाकीयमाख्यानं तत्रैवाक्षेपसंहितं वधः पाण्ड्यस्य च तथा अश्वत्थाम्ना दण्डसेनस्य च ततो दण्डस्य च वधस्तथा द्वैरथे यत्र कर्णेन धर्मराजो युधिष्ठिरः संशयं गमितो युद्धे मिषतां सर्वधान्विनाम् अन्योन्यं प्रति चक्रोधो युधिष्ठिरकिरीटिनो यत्रैवानुनयः प्रोक्तो माधवेनार्जुनस्य हि प्रतिज्ञापूर्वकं चापि वक्षो दुःशासनस्य च भित्त्वा ब्रकोदरो रक्तं पीतवान् यत्र संयुगे द्वैरथे यत्र पार्थेन हतः कर्णो महारथः अष्टमं पर्व निर्दिष्टमेतत् भारतचिन्तकैः एकोनसप्ततिः प्रोक्ता अध्यायाः कर्णपर्वणि चत्वार्यैव सहस्राणि नवश्लोकशतानि च चतुष्षष्टिस्तथा श्लोका पर्वण्यस्मिन् प्रकीर्तिता अतः परं विचित्रार्थं शल्यपर्व प्रकीर्तितं
हतप्रवीरे सैन्ये तु नेता मद्रेश्वरोऽभवत्। यत्र कौमारमाख्यानमभिषेकस्य कर्म च व्रतानि रथयुद्धानि क्रीड्यन्ते यत्र भागशः। विनाशः कुरु मुख्यानां शल्यपर्वणि कीर्त्यते। शल्यस्य निधनं चात्र धर्मराजान्महात्मनः। शकुनेश्च वधोऽत्रैव सहदेवेन संयुगे। सैन्ये च हतभूयिष्ठे किञ्चिच्छिष्टे सुयोधनः। ह्रदं प्रविश्य यत्रासौ संस्तभ्योऽव्यवस्थितः। प्रवृत्तिस्तत्र चाख्याता यत्र भीमस्य लुब्धकैः क्षेपयुक्तैर्वचोभिश्च धर्मराजस्य धीमता। ह्रदात् समुत्थितो यत्र धार्तराष्ट्रोऽत्यमर्षणः। भीमेन गदया युद्धं यत्रासौ कृतवान् सः। समवाये च युद्धस्य रामस्यागमनं विस्मृतम्। सरस्वत्याश्च तीर्थानां पुण्यता परिकीर्तिता। गदायुद्धं च तुमुलमत्रैव परिकीर्तितम्। दुर्योधनस्य राज्ञो अथ यत्र भीमेन संयुगे। उरुभग्नो प्रसह्याजौ गदया भीमवेगया। नवमं पर्व निर्दिष्टमेतदद्भुतमर्थवत्। एकोनषष्टिरध्यायाः पर्वण्यत्र प्रकीर्तिताः। सङ्ख्याता बहुवृत्तान्ताः श्लोकसङ्ख्यात्र प्रकथ्यते। त्रीणि श्लोकसहस्राणि द्विशते विंशतिस्तथा। मुनिना सम्प्रणीतानि कौरवाणां यशोभृता। अतः परं प्रवक्ष्यामि सौप्तिकं पर्व दारुणं। भग्नोरुं यत्र राजानं दुर्योधनमर्षणम्। अपयातेषु पार्थेषु त्रयस्ते अभ्याययुरथाः। कृतवर्मा कृपो द्रोणिः सायाह्नेरुधिरोक्षितं। समेत्य ददृशुर्भूमौ पतितं रणमूर्धनि। प्रतिजज्ञे तृणक्रोधो द्रोणिर्यत्र महारथः। अहत्वा सर्वपञ्चालान् धृष्टद्युम्नपुरोगमान्। पाण्डवांश्च सहामात्यान् न विमोक्ष्यामि दंशनम्। यत्रैव मुक्ता राजानमपक्रम्य त्रयो रथाः। सूर्यास्तमनवेलायामासेदुस्ते महद्वनं। न्यग्रोधस्याथ महतो यत्राधस्तादव्यवस्थिता। ततः काकान् बहून् रात्रौ द्रष्टवो लोकेन हिंसितान्। द्रोणिः क्रोधसमाविष्टः पितुर्वधमनुस्मरन्। पञ्चालान् प्रसुप्तानां वधं प्रति मनो दधे। गत्वा च शिबिरद्वारि दुर्दशं तत्र राक्षसं। घोररूपमपश्यत् सदिवमावृत्यधिष्ठितं। तेन व्याघातमस्त्राणां क्रियमाणमवीक्ष्य च। द्रोणिर्यत्र विरूपाक्षं रुद्रमाराध्य सत्वरः।
तान्निशि विश्वस्तान् द्रष्टुं न पुरोगमान् पञ्चालान् सपरिवारान् द्रौपदेयांश्च सर्वशः कृतकर्मणा च सहितः कृपेण च निजग्निवान् यत्रामुच्यन्त ते पार्थाः पञ्चकृष्णबलाश्रयात् सात्यकिश्च महेश्वासः शेषाश्च निधनं गता पञ्चालां प्रसुप्तानां यत्र द्रोणसुताद्वधः दृष्टद्युम्नस्य सुतेन पाण्डवेषु निवेदितः द्रौपदीपुत्रशोकार्ता पितृभ्रातृवधार्दिता कृतानशनसङ्कल्पा यत्र भर्तृनुपाविशत् द्रौपदी वचनाद्यत्र भीमो भीमपराक्रमः प्रियं तस्याश्चिकीर्षन् वै गदामादाय वीर्यवान् अन्वधावत् सुसंक्रुद्धो भारद्वाजं गुरोः सुतं भीमसेन भयाद्यत्र देवेनाभिप्रचोदितः अपाण्डवा येति रुषा द्रोणैरस्त्रमवास्त्रजत् मैवमित्यब्रवीत् कृष्णः समयंस्तस्य तद्वचः यत्रास्त्रमस्त्रेण च तच्छमयामास फाल्गुनः द्रोणेश्च द्रोहबुद्धित्तं वीक्ष्य पापात्मनस्तदा द्रोणिद्वैपायनादीनां शापाश्चान्योन्यकारिता मणिं तथा समादाय द्रोणपुत्रान् महारथात् पाण्डवाः प्रददुर्हृष्टा द्रौपद्यै जितकाशिनः एतद्वै दशमं पर्व सौप्तिकं समुदाहृतम् अष्टादशास्मिन्नध्यायाः पर्वयुक्ता महात्मना श्लोकानां कथितान्यत्र शतान्यष्टौ प्रसङ्ख्यया श्लोकाश्च सप्ततिः प्रोक्ता मुनिना ब्रह्मवादिना सौप्तिकैशिके सम्बद्धे पर्वण्युत्तमतेजसा अत ऊर्ध्वमिदं प्राहुः स्त्रीपर्वकरुणोदयम् पुत्रशोकाभिसन्तप्तः प्रजाचक्षुर्नराधिपः कृष्णोपनीतां यात्रा सावायसीं प्रतिमां दृढां भीमसेनद्रोहबुद्धिर्धृतराष्ट्रो बभञ्जः तथा शोकाभिषिक्तस्य धृतराष्ट्रस्य धीमतः संसारगहनं बुद्ध्या हेतुभिर्मोक्षदर्शनैः विदुरेण च यत्रास्य राज्ञयाश्वासनं कृतं धृतराष्ट्रस्य चात्रैव कौरवायोधनं तथा शान्तःपुरस्य गमनं शोकार्तस्य प्रकीर्तितं विलापो वीरपत्नीनां यत्रातिकरुणः स्मृतः क्रोधावेशः प्रमोहस्य गान्धारी धृतराष्ट्रयोः यत्र तान् क्षत्रियाः शूरान् सङ्ग्रामेष्वनिवर्तिनः पुत्रान् भ्रातॄन् पितॄंश्चैव ददृशुर्निहतान् रणे पुत्रपौत्रवधार्तायास्तथा त्रैव प्रकीर्तिता गान्धार्याश्चापि कृष्णेन क्रोधोपशमनक्रिया यत्र राजा महाप्राज्ञः सर्वधर्मभृतां वरः
राज्ञां तानि शरीराणि दाह्यामास शास्त्रतः तोयकर्मणि चारब्धे राजा मुदकदानिके गूढोत्पन्नस्य चाख्यानं करणस्य प्रतयात्मनः श्रुतरयैतत्तदिह प्रोक्तं व्यासेन परमर्षिणा एतदेकादशं पर्व शोकवैक्लव्यकारणं प्रणीतं सज्जमनो वैक्लव्याशु प्रवर्तकम् सप्तविंशतिरध्यायाः पर्वण्यस्मिन् प्रकीर्तिता श्लोकसप्तशती चापि पञ्चसप्ततिसंयुता संख्यया भारताख्यानमुक्तं व्यासेन धीमता अतः परं शान्तिपर्व द्वादशं बुद्धिवर्धनं यत्र निर्वेदमापन्नो धर्मराजो युधिष्ठिरः घातयित्वा पितॄन् भ्रातॄन् पुत्रान् सम्बन्धिमातुलान् शान्तिपर्वणि धर्माश्च व्याख्याताः शरतल्पिकाः राजभिर्वेदितव्यास्ते सम्यक् ज्ञानबुभुत्सुभिः आपद्धर्माश्च तत्रैव कालहेतुप्रदर्शिनः यान् बुद्ध्वा पुरुषः सम्यक् सर्वज्ञत्वमवाप्नुयात् मोक्षधर्माश्च कथिता विचित्रा बहुविस्तरा द्वादशं पर्व निर्दिष्टमेतत् प्राज्ञजनप्रियम् अत्र पर्वणि विज्ञेयमध्यानां शतत्रयम् त्रिंशच्चैव तथाध्याया नव चैव तपोधना चतुर्दशसहस्राणि तथा सप्तशतानि च सप्तश्लोकास्तथैवात्र पञ्चविंशतिसंख्यया अत ऊर्ध्वं च विज्ञेयमनुशासनमुत्तमम् यत्र प्रकृतिमापन्नः श्रुत्वा धर्मविनिश्चयम् भीष्मात् भागीरथीपुत्रात् कुरुराजो युधिष्ठिरः व्यवहारो अत्र कात्स्यर्णेन धर्मार्थी यः प्रकीर्तितः विविधानां च दानानां फलयोगाः प्रकीर्तिताः तथा पात्रविशेषाश्च दानानां च परो विधिः आचारविधियोगस्य सत्यस्य च परा गतिः महाभाग्यं गवां चैव ब्राह्मणानां तथैव च रहस्यं चैव धर्माणां देशकालोपसंहितम् एतत् सुबहुवृत्तान्तमुत्तमं चानुशासनं भीष्मस्यात्रैव सम्प्राप्तिः स्वर्गस्य परिकीर्तिता एतत् त्रयोदशं पर्व धर्मनिश्चयकारकम् अध्यायानां शतं तत्र षट्चत्वारिंशदेव तु श्लोकानां तु सहस्राणि प्रोक्तान्यष्टौ प्रसङ्ख्यया ततो अश्वमेधिकं नाम पर्व प्रोक्तं चतुर्दशम् तत्संवर्तमरुत्तीयं यत्राख्यानमनुत्तमम् सुवर्णकोशसम्प्राप्तिर्जन्म चोक्तं परीक्षितः दग्धस्यात्र
तत्राग्निना पूर्वं कृष्णात् सञ्जीवनः पुनः चर्यायां हयमुत्सृष्टं पाण्डवस्यानुगच्छतः तत्र तत्र च युद्धानि राजपुत्रैर्मर्षणैः चित्राङ्गदायाः पुत्रेण पुत्रिकाया धनञ्जयः सङ्ग्रामे बभ्रुवाहेण संशयः चात्र दर्शितः अश्वमेधे महायज्ञे नकुलाख्यानमेव च इत्याश्वमेधिकं पर्व प्रोक्तमेतन्महाद्भुतम् अध्यायानां शतं चैव त्रयोऽध्यायाश्च कीर्तिताः त्रीणि श्लोकसहस्राणि तावन्तेव शतानि च विंशतिश्च तथा श्लोकाः संख्यास्तास्तत्त्वदर्शिनः ततस्त्वाश्रमवासाख्यं पर्व पञ्चदशं स्मृतं यत्र राज्यं समुत्सृज्य गान्धार्या सहितो नृपः धृतराष्ट्रो आश्रमपदं विदुरश्च जगामः यं दृष्ट्वा प्रस्थितं साध्वी प्रथा अप्यनुययो तथा तदा पुत्रराज्यं परित्यज्य गुरुशुश्रूषणे रता यत्र राजा हतान् पुत्रान् पौत्रानन्याश्च पार्थिवान् लोकान्तर्गतान् वीरान् पश्यत् पुनरागतान् ऋषेः प्रसादात् कृष्णस्य दृष्ट्वाश्चर्यमुत्तमम् त्यक्त्वा शोकं सदारश्च सिद्धिं परमिकां गतः यत्र धर्मं समाश्रित्य विदुरः सुगतिं गतः सञ्जयश्च सहामात्यो विद्वान् गावल्गडिर्वशी ददर्शं नारदं यत्र धर्मराजो युधिष्ठिरः नारदाच्चैव शुश्राव वृष्णीनां कदनं महत् एतदाश्रमवासाख्यं पर्वोक्तं महदद्भुतं द्विचत्वारिंशदध्यायाः पर्वैतदभिसङ्ख्यया सहस्रमेकं श्लोकानां पञ्चश्लोकशतानि च षडेव च तथा श्लोकाः सङ्ख्यातास्तत्त्वदर्शिना अतः परं निबोधेदं मौसलं पर्वदारुणं यत्र ते पुरुषव्याघ्राः शस्त्रस्पर्शहता युधि ब्रह्मदण्डविनिस्विष्टाः समीपे लवणाम्भसः आपानेपानकलिता दैवेनाभिप्रचोदिताः वज्रैर्निजघ्नुरितरेतरं यत्र सर्वक्षयं कृत्वा तावुभौ रामकेशवौ नातिचक्रामतुः कालं प्राप्तं सर्वहरं महत् यत्रार्जुनो द्वारवतीमेत्य वृष्णिविना कृतं दृष्ट्वा विषादमगमत्परां चार्तिं नरर्षभः ससङ्कृत्य नरश्रेष्ठं मातुलं शौरिमात्मनः ददर्शं वीराणामापाने वै सशं महत्
शरीरं वासुदेवस्य रामस्य च महात्मनः संस्कारं लभ्ययामाश वृष्णीनां च प्रधानतः सवद्वृद्धबालमादाय द्वारवत्यास्ततो जनं ददर्शापदि कष्टायां गाण्डीवस्य पराभवम् सर्वेषां चैव दिव्यानामस्त्राणां प्रसन्नतां नाशं वृष्णिकलत्राणां प्रभावाणां नित्यताम् दृष्ट्वा निर्वेदमापन्नो व्यासवाक्यप्रचोदितः धर्मराजं समासाद्य सन्न्यासं समरोचयत् इत्येतन्मौसलं पर्व षोडशं परिकीर्तितम् अध्यायाष्टौ समाख्याता श्लोकाञ्च शतत्रयम् श्लोकानां विंशतिश्चैव सङ्ख्यातास्तत्त्वदर्शिना महाप्रस्थानिकं तस्मादूर्ध्वं सप्तदशं स्मृतं यत्र राज्यं परित्यज्य पाण्डवाः पुरुषर्षभाः द्रौपद्या सहिता देव्या महाप्रस्थानमास्थिताः यत्र ते अग्निदद्रशिरे लौहित्यं प्राप्य सागरं यत्राग्निना चोदितश्च पार्थस्तस्मै महात्मने ददौ सम्पूज्य तद्दिव्यं गाण्डीवं धनुरुत्तमं यत्र भ्रातृन्निपतिता द्रौपदीं च युधिष्ठिरः दृष्ट्वा हित्वा जगामैव सर्वाननवलोकयन् एतत् सप्तदशं पर्व महाप्रस्थानिकं स्मृतं यत्राध्यायास्त्रयः प्रोक्ता श्लोकानां च शतत्रयम् विंशतिश्च तथा श्लोकाः सङ्ख्यातास्तत्त्वदर्शिना स्वर्गपर्व ततो गेयं दिव्यं यत्तदमानुषं प्राप्तं दैवरथं स्वर्गान्नेष्टवान् यत्र धर्मराट् आरोढुं सुमहाप्राज्ञ आनृशंस्याच्छुना विना तामस्या विचलां ज्ञात्वा स्थितिं धर्मे महात्मनः स्वरूपं यत्र तत्यक्त्वा धर्मेणाशौ समन्वितः स्वर्गं प्राप्तः स च तथा यातना विपुला भृशं देवदूतेन नरकं यत्र व्याजेन दर्शितं शुश्राव यत्र धर्मात्मा भ्रातॄणां करुणागिरः निदेशे वर्तमानानां देशे तत्रैव वर्तताम् अनुदर्शितश्च धर्मेण देवराजेन पाण्डवः आप्लुत्याकाशगङ्गायां देहं त्यक्त्वा समानुषं स्वधर्मनिर्जितं स्थानं स्वर्गे प्राप्य स धर्मराट् मुमुदे पूजितः सर्वैरेन्द्रैः सुरगणैः सह एतदष्टादशं पर्व प्रोक्तं व्यासेन धीमता अध्यायाः पञ्चसङ्ख्याताः पर्वण्यस्मिन् महात्मना
श्लोकानां द्वेषते चैव प्रसङ्ख्याते तपोधन नवश्लोकांस्तथैवान्यैः सङ्ख्याताः परमर्षिण अष्टादशैवमेतानि युक्तान्यशेषतः खिलेषु हरिवंशस्य भविष्यं च प्रकीर्तितम् दशश्लोकसहस्राणि विंशतिश्लोकशतानि च खिलेषु हरिवंशे च सङ्ख्यातानि महर्षिणा एतत् सर्वं समाख्यातं भारते पर्वसङ्ग्रहः अष्टादश समाजग्मुरक्षौहिण्यो युयुत्सया तन्महादारुणं युद्धमहान्यष्टादशाभवत् यो विद्याच्चतुरो वेदान् साङ्गोपनिषदो द्विजः न चाख्यानमिदं विद्यान्नैव स स्यात् विचक्षणः अर्थशास्त्रमिदं प्रोक्तं धर्मशास्त्रमिदं महत् कामशास्त्रमिदं प्रोक्तं व्यासेनामितबुद्धिना श्रुत्वा त्विदमुपाख्यानं श्राव्यमन्यन्न रोचते पुंस्कोकिलहृतं श्रुत्वा रुक्ष्वाध्वांक्षयस्य वागिव इतिहासोत्तमादस्माज्जायन्ते कविबुद्धयः पञ्चभ्य इव भूतेभ्यो लोकसंविधयस्त्रयः अस्याख्यानस्य विषये पुराणं वर्तते द्विजाः अन्तरिक्षस्य विषये प्रजा इव चतुर्विधा क्रियागुणानां सर्वेषामिदमाख्यानमाश्रयः इन्द्रियाणां समस्तानां चित्रा इव मनः क्रियाः अनाश्रित्यैतदाख्यानं कथा भुवि न विद्यते आहारमनपाश्रित्य शरीरस्येव धारणम् इदं कविवरैः सर्वैराख्यानमुपजीव्यते उदयप्रेप्सुभिर्भृत्यैरभिजात् शिवेश्वरः अस्य काव्यस्य कवयो न समर्थाः विशेषणे साधोरिव गृहस्थस्य शेषास्त्रय इवाश्रमाः धर्मे मतिर्भवतु वः सततोत्थितानां स ह्येक एव परलोकगतस्य बन्धुः अर्थाः स्त्रियश्च निपुणैरपि सेव्यमाना नैवाप्तभावमुपयान्ति न च स्थिरत्वं द्वैपायनोष्ठपुटनिःसृतप्रमेयं पुण्यं पवित्रमथ पापहरं शिवं च यो भारतं समाधिगच्छति वाच्यमानं किं तस्य पुष्करजलैरभिषेचनेन यदहना कुरुते पापं ब्रह्मणस्त्विन्द्रियश्चरन् महाभारतमाख्याय सन्ध्यां मुच्यति पश्चिमं यद् रात्रौ कुरुते पापं कर्मणा मनसा गिरा महाभारतमाख्याय पूर्वां सन्ध्या प्रमुच्यते योगोशतं कनकशृङ्गमयं ददाति विप्राय वेदविदुषे च बहुश्रुताय पुण्यं च भारतकथां शृणुयाच्च नित्यं तुल्यं फलं भवति तस्य च तस्य चैव आख्यानं
तदिदमनुत्तमं महार्धं विज्ञेयं महतिः पर्वसङ्ग्रहेण श्रुत्वादौ भवति नृणां सुखावगाहं विस्तीर्णं लवणजलं यथा प्लवेन। इति श्रीमहाभारते आदिपर्वणि पर्वसंग्रहपर्वणि द्वितीयोऽध्यायः।